अथ सप्तमोऽध्यायः। श्रीशुक उवाच एवं ब्रुवाणम् मैत्रेयम् द्वैपायनसुतो बुधः प्रीणयन्निव भारत्या विदुरः प्रत्यभाषत। विदुर उवाच ब्रह्मन् कथम् भगवतः चिन्मात्रस्याविकारिणः लीलया चापि युज्येरन् निर्गुणस्य गुणाः क्रियाः। क्रीडायाम् उद्यमोर्भस्य कामश्चिक्रीडिशान्यतः स्वतस्तृप्तस्य च कथम् निवृत्तस्य सदान्यतः। अस्राक्षीद् भगवान् विश्वम् गुणमय्यात्ममायया तया संस्थापयत्येतत् भूयः प्रत्यपिधास्यति। देशतः कालतो योऽसौ अवस्थातः स्वतोऽन्यतः अविलुप्तावबोधात्मा स युज्येता जया कथम्। भगवानेक एवैष सर्वक्षेत्रेषु अवस्थितः अमुष्य दुर्भगत्वम् वा क्लेशो वा कर्मभिः कुतः। एतस्मिन् मे मनो विद्वन् खिद्यते अज्ञानसङ्कटे तन्नः पराणुद विभो कश्मलम् मानसम् महत्। श्रीशुक उवाच स इत्थम् चोदितः क्षत्र तत्त्वजिज्ञासुना मुनिः प्रत्याह भगवच्चित्तः स्मयन्निव गतस्मयः। मैत्रेय उवाच सेयम् भगवतो माया यन्नयेन विरुध्यते ईश्वरस्य विमुक्तस्य कार्पण्यम् उत बन्धनम्। यदर्थेन विनामुष्य पुंस आत्मविपर्ययः प्रतीयत उपद्रष्टुः स्वशिरश्छेदनादिकः। यथा जले चन्द्रमसः कम्पादिः तत्कृतो गुणः दृश्यते असन्नपि द्रष्टुः आत्मनो अनात्मनो गुणः। स वै निवृत्तिधर्मेण वासुदेवानुकम्पया भगवद्भक्तियोगेन तिरोधत्ते शनैरिह। यदेन्द्रियोपरामोत द्रष्ट्रात्मनि परेहरौ विलीयन्ते तदा क्लेशाः संसुप्तस्येव कृत्स्नशः। अशेषसङ्क्लेशशमम् विधत्ते गुणानुवादश्रवणम् मुरारेः। कुतः पुनः तच्चरणारविन्द परागसेवारतिरात्मलब्धा। विदुर उवाच सञ्चिन्नः संशयो मह्यम् तव सूक्तासिना विभो उभयत्रापि भगवन् मनो मे सम्प्रधावति। साद्वेतद्व्याहृतम् विद्वन् आत्ममायायनम् हरेः आभात्यपार्थम् निर्मूलम् विश्वमूलम् न यद्बहिः। यश्च मूढतमो लोके यश्च बुद्धेः परम् गतः तावुभौ सुखमेधेते क्लिश्यत्यन्तरितो जनः। अर्थाभावम् विनिश्चित्य प्रतीतस्यापि नात्मनः ताम् चापि युष्मच्चरण सेवयाहम् पराणुदे। यत्सेवया भगवतः कूटस्थस्य मधुद्विषः रतिरासो भवेत्तीव्रः पादयोर्व्यसनार्दनः। दुरापाह्यल्पतपसः सेवा वैकुण्ठवर्त्मसु यत्रोपगीयते नित्यम् देवदेवो जनार्दनः। सृष्ट्वाग्रे महदादीनि सविकाराण्यनुक्रमात् तेभ्यो विराजमुद्धृत्य तमनुप्राविशद्विभुः। यमाहुराद्यम् पुरुषम् सहस्राङ्घ्र्योरुबाहुकम् यत्र विश्व इमे लोकाः सविकासम् समासते। यस्मिन् दशविधः प्राणः सेन्द्रियार्तेन्द्रियस्त्रिवृत्
त्वयेरितो यतो वर्णाः तद्विभूतिर्वदस्व नः। यत्र पुत्रैश्च पौत्रैश्च नप्तृभिः सह गोत्रजैः प्रजाविचित्राकृतय आसन् याभिरिदं ततम्। प्रजापतीनां सपतिः चक्लुपे कान् प्रजापतीन् सर्गांश्चैवानुसर्गांश्च मनून्मन्वन्तराधिपान्। एतेषामपि वंशांश्च वंशानुचरितानि च उपर्यधश्च ये लोका भूमेर्मित्रात्मजासते। तेषां संस्थां प्रमाणं च भूर्लोकस्य च वर्णय। तिर्यङ्मानुषदेवानां सरीसृपपतत्रिणां वदनः सर्गसंव्यूहम् गार्भस्वेदद्विजोद्भिदाम्। गुणावतारैर्विश्वस्य सर्गस्थित्यप्ययाश्रयम् सृजतः श्रीनिवासस्य व्याचक्ष्वोदारविक्रमम्। वर्णाश्रमविभागांश्च रूपशीलस्वभावतः ऋषीणां जन्मकर्मादि वेदस्य च विकर्षणम्। यज्ञस्य च विधानानि योगस्य च पतः प्रभो नैष्कर्म्यस्य च साङ्ख्यस्य तन्त्रं वा भगवत् स्मृतम्। पाकण्डपतवैषम्यं प्रतिलोमनिवेशनम् जीवस्य गतयो याश्च यावतीर्गुणकर्मजाः। धर्मार्थकाममोक्षाणां निमित्तान्यविरोधतः वार्ताया दण्डनीतेश्च श्रुतस्य च विधिं पृथक्। श्राद्धस्य च विधिं ब्रह्मन् पितॄणां सर्गमेव च। ग्रहनक्षत्रताराणां कालावयवसंस्थितिम् दानस्य तपसो वापि यच्चेष्टा पूर्तयोः फलम्। प्रवासस्तस्य यो धर्मो यश्च पुंस उतापदी। येन वा भगवान् स्तुष्येत् धर्मयोनिर्जनार्दनः सम्प्रसीदति वा येषाम् एतदाख्याहि चानघाम्। अनुव्रतानां शिष्याणां पुत्राणां च द्विजोत्तमाम् अनापृष्टम् अपि ब्रूयुः गुरवो दीनवत्सलाः। तत्त्वानां भगवंस्तेषां कतिधा प्रतिसङ्क्रमः तत्रेमं क उपासीरन् कवुस्विद् अनुशेरते। पुरुषस्य च संस्थानं स्वरूपं वा परस्य च ज्ञानं च नैगमं यत्तद् गुरुशिष्यप्रयोजनम्। निमित्तानि च तस्येह प्रोक्तानि अनघसूरिभिः स्वतो ज्ञानं कुतः पुंसां भक्तिर्वैराग्यमेव वा। एतान्मे पृच्छतः प्रश्नान् हरेः कर्म विवित्सया ब्रूहि मे ज्ञस्य मित्रत्वात् अजया नष्टचक्षुषः। सर्वे वेदाश्च यज्ञाश्च तपोदानानि चानघा जीवाभयप्रदानस्य न कुर्वीरन् कलामपि। श्रीशुक उवाच स इत्थम् आपृष्टपुराणकल्पः कुरु प्रधानेन मुनिप्रधानः प्रवृद्धहर्षो भगवत्कथायाम् सञ्चोदितस्तं प्रहसन्निवाह। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे सप्तमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।